खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबादयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने त्रिंशत्तमः श्लोकः न परीप्सां जिहासां वा पुंसः शास्त्रं करोति हि निजे एव तु ते यस्मात् पश्वादावपि दर्शनात्। पूर्वस्मिन् श्लोके शास्त्रम् इच्छां वा अनिच्छां वा न जनयति। सुखप्राप्तौ इच्छां वा दुःखनिवृत्तं निवृत्तौ इच्छां वा शास्त्रं न जनयति। तर्हि शास्त्रं किं करोति इति चेत् यः इष्टं किञ्चित् प्राप्तुमिच्छति अथवा अनिष्टं परिहर्तुमिच्छति तस्य कृते उपायान् शास्त्रं प्रकाशयत्येव केवलम्। तस्मात् शास्त्रं ज्ञापकमेव भवति न तु कारकम् इति पूर्वस्मिन् श्लोके उदीरितम्। इदानीम् अग्रिमस्य श्लोकस्य सम्बन्धः एवं तावत् प्रत्यक्षानुमानागमप्रमाणावष्टम्भात् आत्मनः निरतिशयसुख हिताव्यतिरेकसिद्धेः अहितस्य च षष्ठगोचरवत् स्वत एव अनभिसम्बन्धात् एवं स्वाभाव्यात्मानवबोधमात्रादेव हितं मे स्याद् अहितं मयि मा भूत् इति मिथ्याज्ञानं तु ऊषरशुक्तिकानवबोधोत्थमिथ्याज्ञानवत् प्रवृत्तिनिमित्तम् इति निर्धारितम्। शास्त्रं च न पदार्थशक्त्याधानकृदिति अथ एतस्यैव उत्तरस्य प्रपञ्च आरभ्यते। यत् पूर्वस्मिन् श्लोके संक्षेपेणाभिप्रेतं तस्य प्रपञ्चनं तस्य विस्तारः अस्मात् श्लोकादारभ्य क्रियते। एवं तावत् अत्र व्याख्यानं पश्यामः। पूर्वश्लोकोक्तम् अर्थं सोपस्कारम् अनूद्य वर्तिष्यमाणस्य ग्रन्थस्य तात्पर्यमाह। पूर्वस्मिन् श्लोके यः अर्थः अभिहितः तम् अर्थं सोपस्कारम् इत्युक्ते साध्याहारम्। पूर्वस्मिन् श्लोके यदुक्तं तस्य स्पष्टतायै कश्चित् अध्याहारः अपेक्ष्यते। अन्यदपि किञ्चित् वक्तव्यं भवति। तेन सह पूर्वश्लोकोक्तम् अर्थं
अनूद्य तस्य अनुवादं कृत्वा वर्तिष्यमाणस्य ग्रन्थस्य तात्पर्यम् आह। यः अग्रिमः ग्रन्थभागः तस्य तात्पर्यमुच्यते। एवं तावदिति एवं तावत् प्रत्यक्षानुमान आगम प्रमाणावष्टम्भात् एतानि त्रीणि प्रमाणानि व्याख्याने उक्तानि सन्ति। तत्र किं प्रत्यक्षम् इति प्रत्यक्षादीनि प्रमाणानि त्रीणि प्रमाणानि निर्दिष्टानि सन्ति। तत् कुत्र इत्युक्ते आत्मा स्वतः एव सुखस्वरूपः, तस्मात् इष्टं प्राप्तव्यं नास्ति, अपि च स्वतः एव असंगरूपः, तस्मात् अनिष्टं किंचित् परिहार्यं नास्ति इत्यत्र त्रीणि प्रमाणानि व्याख्याने निर्दिष्टानि सन्ति। तत्र 39तमे पृष्ठे अस्मिन् ग्रन्थे दृश्यताम् वैषयिकसुखाभावेऽपि सुषुप्ते इति अनुमानं निर्दिष्टं वर्तते। तत् प्रत्यक्षं स्वानुभवसिद्धत्वात् इति प्रत्यक्षं प्रमाणं निर्दिष्टं वर्तते। ततः परम् अनुमानमुदीरितं, ततः परम् आगमप्रमाणं श्रुतिः उदीरिता वर्तते। एवं प्रमाणत्रयेण आत्मनः निरतिशयसुखाव्यतिरेकसिद्धिः, आत्मा निरतिशयसुखस्वरूपः इत्येतत् प्रमाणत्रयेण सिद्ध्यति। तदेव अत्र मूले प्रदर्श्यते। प्रत्यक्षानुमानागमप्रमाणावष्टम्भात् एतैः त्रिभिः प्रमाणैः आत्मनः निरतिशयसुखहिताव्यतिरेकसिद्धेः, आत्मा निरतिशयसुखस्वरूपः, कदाचित् निरतिशयसुखस्वरूपं न व्यभिचरति आत्मा इत्येतत् सिद्धं भवति प्रत्यक्षादिभ्यः त्रिभ्यः प्रमाणेभ्यः। अपि च अहितस्य च षष्ठगोचरवत् स्वत एव अनभिसंबन्धात् अहितं दुःखादिकम् आत्मनि सम्बद्धं नास्ति। कथम् इत्युक्ते षष्ठगोचरवत् इति। षष्ठगोचरवत् इत्युक्ते अभाववत् इत्यर्थः। षट् प्रमाणानि सन्ति इति वेदान्ते प्रसिद्धं, शास्त्रे प्रसिद्धं वर्तते। तेषु षट्सु प्रमाणेषु षष्ठं प्रमाणं किम्? अनुपलब्धिः। प्रत्यक्षम्, अनुमानम्, उपमानम्, अर्थापत्तिः, अनुपलब्धिः, अर्थापत्तिः, शब्दम्, आगमः, अनुपलब्धिः। अनुपलब्धिः षष्ठं प्रमाणं भवति। षष्ठस्य प्रमाणस्य विषयः कः भवति इति चेत् अभावो भवति। अनुपलब्धेः विषयः भवति अभावः। तस्मात् अभावः षष्ठप्रमाणगोचरः इत्युच्यते। यथा अभावः केनचित् सम्बद्धो न भवति, तथैव
अहितम् अपि आत्मना सह कदाचित् सम्बद्धं न भवति इत्यभिप्रायः। अत्र षष्ठप्रमाणवत् इति उदाहरणं प्रदर्शितम्। यथा अभावः केनचित् सम्बद्धो न भवति तथैव अहितम् अपि आत्मना सह सम्बद्धं न भवति इति असम्बन्धे दृष्टान्तः प्रदर्शितो भवति षष्ठगोचरवत् इति। स्वतः एव अनभिसम्बन्धात् स्वरूपतः एव अहितम् आत्मना सह न सम्बध्यते। तस्मात् एवं आत्मानवबोधमात्रादेव हितं मे स्यात् अहितं मे मा भूदिति मिथ्याज्ञानम्। तस्मात् मे हितं स्यात् इति या इच्छा भवति सा कथं भवितुमर्हति? हितं तु अस्माकं स्वरूपमेव। तस्मात् हितप्राप्तौ या इच्छा भवति सा इच्छा मिथ्याज्ञानकृता एव भवति। अपि च हितं मे स्यात् इति या इच्छा भवति सा मिथ्याज्ञानपुरस्सरा भवति। अहितं मे मा भूदिति अहितनिवृत्त्यर्थं या इच्छा भवति सापि मिथ्याज्ञानपूर्विका एव भवति इति। एवं स्वाभाव्यात्म अनवबोधमात्रादेव आत्मस्वरूप अनवबोधादेव हितं मे स्यात् अहितं मे मा भूदिति इच्छा भवति। ऊषरशुक्तिकानवबोधोत्तमिथ्याज्ञानवत्। इयम् इच्छा मिथ्याज्ञानम् एव इति। मिथ्याज्ञानम् हितं मे स्यात् अहितं मे मा भूदिति मिथ्याज्ञानम्। एवं या अस्माकं चिन्ता भवति सापि मिथ्याज्ञानमेव भवति। मया हितं प्राप्तव्यम् इति यदस्माभिश्चिन्त्यते तदपि मिथ्याज्ञानमेव। मया हितं प्राप्तव्यम् इति यदस्माभिर्विचार्यते यदस्माभिश्चिन्त्यते तद्मिथ्याज्ञानम्। कुतः? अस्माभिः हितं प्राप्तव्यं नास्ति। अत्र वस्तुतः इच्छा नोच्यते, किन्तु इच्छायाः हेतुभूतं यज्ञानं वर्तते। आदौ अस्माभिश्चिन्त्यते मया हितं प्राप्तव्यम् इति। हितं किञ्चित् मया प्राप्तव्यमस्ति इति किञ्चित् ज्ञानं भवति। तादृशं ज्ञानम् इच्छां जनयति। तस्मादत्र हितेच्छा हेतुभूतं ज्ञानमुक्तं वर्तते। हितं मे स्यात् इति। हितं मे स्यात् अहितं मे मा भूदिति यज्ञानं वर्तते तत् मिथ्याज्ञानम्। इत्युक्ते अनवबोधादेव भवति ईदृशं ज्ञानम्। यदा अस्माभिः आत्मनः स्वरूपं ज्ञायते, यदा आत्मनः स्वरूपं ज्ञातं भवति तदा ईदृशं ज्ञानं न भवितुमर्हति। मम हितं किञ्चित् प्राप्तव्यमस्ति इति ज्ञानं तदा न भवितुमर्हति। तस्मादिदं मिथ्याज्ञानम्। तत्र दृष्टान्तः प्रदर्श्यते।
ऊषरशुक्तिकानवबोधोत्थमिथ्याज्ञानवत् यथा ऊषरस्वरूपं न ज्ञायते मरुभूमेः ऊषरस्य स्वरूपं न ज्ञायते तदा अस्माभिः तत्र जलमस्ति इति चिन्त्यते। तत्र जलम् अस्ति, मया इदं जलं पातव्यं, मम पानयोग्यमिदं जलम् इति मिथ्याज्ञानं भवति। यदा तत्र जलबुद्धिर्भवति तदा मया इदं जलं पातव्यम् इति मिथ्याज्ञानं भवति। तन्मिथ्याज्ञानं तद्विषयिकाम् इच्छां जनयति। अपि च शुक्तिका अनवबोधोऽपि, शुक्तिका अज्ञानमपि इच्छां जनयति। तत्र रजतबुद्धिं जनयित्वा इदं रजतम् इति बुद्धिं जनयित्वा रजतं मया प्राप्तव्यमस्ति इति मिथ्याज्ञानं जनयित्वा इच्छां जनयति। तथैव इदमपि मिथ्याज्ञानं, सुखं मया प्राप्तव्यं, दुःखं मया परिहार्यम् इति अज्ञानं तदपि मिथ्याज्ञानमेव। इदं मिथ्याज्ञानं प्रवृत्तिनिमित्तम्। ईदृशं यद् मिथ्याज्ञानं वर्तते तदेव प्रवृत्तिनिमित्तं भवति। यदा सुखं प्राप्तव्यम् इति ज्ञायते तदा तस्मिन् इच्छा भवति। सुखप्राप्त्यर्थम् इच्छा भवति। सा इच्छा प्रवृत्तिं जनयति। ज्ञानजन्या भवेदिच्छा, इच्छाजन्या कृतिर्भवेत् इत्युच्यते खलु। ज्ञानजन्या इच्छा भवति, इच्छाजन्या कृतिर्भवति, क्रिया भवति, प्रवृत्तिर्वा निवृत्तिर्वा भवति। तस्मात् पूर्वस्मिन् श्लोके तथा निर्धारितं भवति। अर्थतः यद्यपि पूर्वस्मिन् श्लोके शब्दतः तन्नोक्तं तथापि अर्थतः इदमभिप्रेतं भवति। शास्त्रञ्च न पदार्थशक्त्याधानकृत् इति। शास्त्रं पदार्थशक्तिं न आधत्ते, पदार्थशक्तिं न जनयति। यदा शास्त्रं यदि अग्निः उष्णः इति वदति, एवं चिन्त्यतां, शास्त्रं वदति अग्निरुष्णः इति। वस्तुतः शास्त्रेण न वक्तव्यं, किन्तु केनचित् उच्यते तथा। यदि अग्निरुष्णः इति शास्त्रेण उच्यते चेत् अग्नेः औष्ण्यं शास्त्रेण क्रियते वा? न क्रियते। अग्नेः औष्ण्यं पूर्वमेव वर्तते, सिद्धं वर्तते। शास्त्रेण तत् केवलं प्रकाश्यते एव। स्वर्गम् अस्ति इति शास्त्रं वदति चेत् स्वर्गं शास्त्रेण क्रियते वा इति चेन्न क्रियते। इत्युक्ते शास्त्रं किञ्चित् पदार्थं न जनयति। शास्त्रं केवलं ज्ञापकं भवति इत्यभिप्रायः। शास्त्रं न पदार्थशक्त्याधानकृत् इति। इत्युक्ते शास्त्रं कारकं न भवति, किन्तु ज्ञापकं भवति। अथ एतस्यैव उत्तरत्र प्रपञ्चः आरभ्यते। एतस्य एव अभिप्रायस्य प्रपञ्चः इत्युक्ते विस्तरेण प्रतिपादनम् उत्तरत्र आरभ्यते। उत्तरेषु अग्रिमेषु श्लोकेषु क्रियते। न परीप्सां जिहासां मा पुंसः शास्त्रं करोति हि।
निजे एव तु ते यस्मात् पश्वादावपि दर्शनात्। अत्र व्याख्याने किञ्चिदुक्तं वर्तते। शास्त्रञ्च इति उत्तरार्धानुवादः। शास्त्रञ्च इति अत्र सम्बन्धग्रन्थे शास्त्रञ्च न पदार्थशक्त्याधानकृत् इति उत्तरार्धस्य अनुवादः। इत्युक्ते पूर्वस्य श्लोकस्य उत्तरार्धस्य अनुवादः। उपायान् प्राप्तिहानार्थान् शास्त्रं भासयते अर्कवत् इत्यस्य उत्तरार्धस्य अनुवादः अनेन वाक्येन कृतो भवति। पदार्थशक्त्याधानकृत् इत्यत्र व्याख्यानं वर्तते। पदार्थानां शक्तिं, पदार्थानां या शक्तिर्वर्तते तां शक्तिं शास्त्रं न जनयति। तत् कीदृशी सा शक्तिः कीदृशी इत्यत्र दृष्टान्ताः प्रदर्श्यन्ते। आत्मनः कर्तृत्वभोक्तृत्वादिशक्तिम् इत्युक्ते आत्मनि कर्तृत्वं वा भोक्तृत्वं वा शास्त्रं न जनयति। स्वर्गादेश्च साध्यत्वशक्तिं, स्वर्गादौ यत् साध्यत्वं वर्तते, स्वर्गादिषु फलेषु यत् कर्मसाध्यत्वं वर्तते तदपि शास्त्रं न जनयति। तेषु स्वर्गादीनि सन्ति, तेषु कर्मसाध्यत्वम् अपि पूर्वमेव सिद्धं वर्तते। यदि किञ्चित् कर्म क्रियते स्वर्गं प्राप्यते एव। शास्त्रं तद् बोधयत्येव केवलं, तत् शास्त्रेण न जन्यते इत्यभिप्रायः। यागादेः साधनत्वशक्तिञ्च, यागस्य यत् सामर्थ्यं वर्तते, स्वर्गादिफलप्राप्तये यत् सामर्थ्यं वर्तते तदपि शास्त्रेण न जन्यते, तदपि यागादिषु वर्तते एव। यागानां साधनत्वं वर्तते एव, न शास्त्रेण जन्यते, शास्त्रेण केवलं ज्ञाप्यते इति। साधनत्वशक्तिञ्च न आधत्ते किन्तु प्रकाशयत्येव इति उक्तम् इत्यर्थः। इत्येतत् पूर्वस्य श्लोकस्य उत्तरार्धे अभिहितं भवति। इदानीं श्लोकं पश्यामः। न परीप्सां जिहासां वा पुंसः शास्त्रं करोति हि, तदेवात्र अभिधीयते। शास्त्रं पुंसः परीप्सां जिहासां वा न करोति। परीप्सामित्युक्ते इच्छां न जनयति। इष्टप्राप्तौ इच्छां शास्त्रं न करोति। जिहासाम् इत्युक्ते हातुमिच्छा, जिहासा। अनिष्टस्य परिहारार्थं या इच्छा भवति तादृशीम् इच्छामपि शास्त्रं न जनयति। इष्टप्राप्तौ इच्छा अपि च अनिष्टनिवृत्तौ इच्छा च अस्माकं स्वाभाविकी भवति, अविद्याकृता भवति। तस्मात् शास्त्रं तन्न जनयति। तर्हि तादृशी इच्छा कथं भवति इति चेत् निजे एव तु ते यस्मात् ते निजे एव, ते इत्युक्ते परीप्सा जिहासा च, ते परीप्सा जिहासे। निजे एव इत्युक्ते स्वाभाविके इत्यभिप्रायः। स्वाभाविके इत्युक्ते अविद्याकृते इत्यभिप्रायः।
तत्कथमवगम्यते? इच्छा अस्माकं स्वाभाविकी भवति इति कथमवगम्यते इति चेत् पश्चादावपि दर्शनात्। एते परीप्साजिहासे पश्चादिषु अपि दृश्येते। पशुः अपि किञ्चिदिष्टं प्राप्तुमिच्छति, किञ्चिदनिष्टं परिहर्तुमिच्छति। तस्मात् ईदृशी इच्छा स्वाभाविकी वर्तते, तत्र शास्त्रं नापेक्ष्यते। पशुना शास्त्रं नाधीतं खलु। यदि शास्त्रम् इच्छां जनयति तर्हि पशूनाम् इच्छा कथं भवितुमर्हति? येन शास्त्रं पठितं तस्य एव इच्छा स्यात्। इदानीम् अग्रिमस्य श्लोकस्य सम्बन्धः। उक्तं तावत् अनवबुद्धवस्तुयाथात्म्य एव विधिप्रतिषेधशास्त्रेषु अधिक्रियते इति। अथ अधुना विषयस्वभावानुरोधेन प्रवृत्त्यसम्भवं वक्तुकाम आह। पूर्वं किमुक्तम्? उक्तं तावदित्युक्ते पूर्वम् एतदुक्तं भवति। किम्? अनवबुद्धवस्तुयाथात्म्यः एव। अनवबुद्धं वस्तुयाथात्म्यं येन सह अनवबुद्धवस्तुयाथात्म्यः बहुव्रीहिसमासः। तादृशः एव इत्युक्ते अज्ञानी एव विधिप्रतिषेधशास्त्रेषु अधिक्रियते। विधिशास्त्रेषु वा प्रतिषेधशास्त्रेषु वा तस्यैव अधिकारो भवति। इत्युक्ते यः अज्ञानी भवति तस्यैव इष्टप्राप्तौ इच्छा भवति। तस्मात् तेन एव विधिरनुष्ठेयो भवति। विधौ प्रवृत्तिर्भवति, कर्मसु प्रवृत्तिर्भवति। अपि च यः अनिष्टं परिहर्तुमिच्छति सः एव प्रतिषेधशास्त्रं श्रुत्वा अनिष्टपरिहारेच्छया अधर्मान् निवर्तते, प्रतिषिद्धात् कर्मणः निवर्तते। तस्मात् तादृशः एव अज्ञानी एव विधिप्रतिषेधशास्त्रेषु अधिकारी भवति इति एतत् पूर्वम् अभिहितं वर्तते। अथ अधुना अनेन किमभिप्रेतमित्युक्ते यः आत्मनः याथात्म्यम् अवगच्छति सः कर्मसु न अधिकरोति। तस्य कर्मणि अधिकारो नास्ति इत्यभिप्रायः। तस्मात् कर्म मोक्षसाधनं न भवति इत्येतदभिप्रेतं भवति। अथ अधुना विषयस्वभावानुरोधेन प्रवृत्त्यसम्भवं वक्तुकामः आह। अथ अधुना इदानीम् अग्रिमे श्लोके विषयस्वभावानुरोधेन यदि विषयस्य स्वभावः पर्यालोच्यते, विषयः इत्युक्ते आत्मज्ञानस्य यः विषयो भवति तस्य यः स्वभावो वर्तते सः स्वभावः यदा पर्यालोच्यते तदापि एवम् अवगम्यते। प्रवृत्तिः तस्मिन् आत्मनि प्रवृत्तिर्न सम्भवति इति। सः आत्मा कर्मप्राप्यो न भवति।
इत्येतत् अवगम्यते। एवं स्वभावानुरोधेन विषयस्वभावानुरोधेन प्रवृत्ति असंभवं वक्तुकामः वक्तुमिच्छन् ग्रन्थकर्ता आह। अग्रिमः श्लोकः पठ्यते। लिप्सते ज्ञानतो लब्धम् कंठे चामीकरं यथा वर्जितं च स्वतो भ्रान्त्या छायायामात्मनो यथा भयान्मोहावनद्धात्मा रक्षः परिजिहीर्षति यच्चापरिहृतं वस्तु तथा लब्धं च लिप्सते। व्याख्यानं पश्यामः। पूर्वं कर्म प्रवृत्ति हेतु निरूपणेन अत्र व्याख्याने सम्बन्धग्रन्थस्य अभिप्रायः प्रदर्श्यते। पूर्वम् इत्युक्ते पूर्वेषु श्लोकेषु कर्म प्रवृत्ति हेतु निरूपणेन कैवल्यस्य कर्मसाध्यत्वं निराकृतम्। कर्म प्रवृत्तौ हेतुः किं कः इत्येतद् निरूप्य कैवल्यस्य कर्मासाध्यत्वं निराकृतम्। कैवल्यम् इत्युक्ते मोक्षः। मोक्षः कर्मसाध्यो न भवति इत्येतत् प्रतिपादितम्। कथं प्रतिपादितम् इत्युक्ते कर्मप्रवृत्तौ हेतुः कः इत्युक्त्वा कर्मप्रवृत्तौ हेतुर्भवति अज्ञानम्। तस्मात् कर्मप्रवृत्तिः मोक्षसाधनं न भवितुमर्हति इति अभिप्रेतम्। अधुना अविद्याविषयात्मस्वरूपपर्यालोचनया अपि अविद्यायाः यः विषयः सः एव विद्यायाः अपि विषयो भवति। यः अविद्यायाः विषयो भवति सः एव विद्यायाः अपि विषयो भवति। ज्ञानात् पूर्वं सः अविद्यायाः विषयः आसीत्, ज्ञानादूर्ध्वं विद्यायाः विषयो भवति। अविद्याविषयात्मस्वरूपपर्यालोचनया अपि कर्मसु प्रवृत्त्यसम्भवं दर्शयितुम् आहा उक्तम् इत्यादि। उक्तं तावदित्यादि। तदेतत् प्राप्तव्यस्य परिहार्यस्य च प्रत्येकं द्वैविध्यं दर्शयति। प्राप्तं द्विविधं भवति, परिहार्यम् अपि द्विविधं भवति इति। प्राप्तं परिहार्यं च प्रत्येकं द्विविधं भवति। प्राप्यं द्विविधं भवति। कथम्? एकं प्राप्तमेव प्राप्यं भवति कदाचित्, प्राप्तम् एव प्राप्यं भवति, कदाचित् अप्राप्तं प्राप्यं भवति। एवं प्राप्यं द्विविधं भवति। अपि च परिहार्यम् अपि द्विविधम्। एकं परिहृतम् एव कदाचित् परिहार्यं भवति, कदाचित् अपरिहृतं परिहार्यं भवति इति। परिहार्यम् अपि द्विविधं भवति इत्येतत् अग्रिमयोः श्लोकयोरुच्यते।
आदौ प्राप्यं द्विविधं कथं भवति, प्राप्यं परिहार्यं च प्रथमं कीदृशं भवति इत्येतत् प्रदर्श्यते। कदाचित् प्राप्तमेव प्राप्यं भवति, तत् कथं लिप्सते अज्ञानतः लब्धं कंठे चामीकरं यथा, यथा कंठे चामीकरं कस्याश्चित् वनितायाः कंठे एव चामीकरं वर्तते, कंठे एव चामीकरो वर्तते। चामीकरः इत्युक्ते आभरणविशेषः, स्वर्णाभरणविशेषः। सः चामीकरः तस्याः कंठे एव वर्तते, किन्तु सः चिन्तयति, सा चिन्तयति, सा स्त्री चिन्तयति, सा स्त्रीः चिन्तयति, मया चामीकरं, मम चामीकरं नष्टम् इति। सः चामीकरः प्राप्तव्यः, नष्टो मम चामीकरः, सः प्राप्तव्यः इति चिन्तयति। यथा कंठे चामीकरं लब्धम् एव, वस्तुतः प्राप्तमेव वर्तते, तथापि अज्ञानतः लिप्सते इत्युक्ते प्राप्तुमिच्छति। मया चामीकरः प्राप्तव्यः इति इच्छति। इदमेव प्राप्तं प्राप्यं भवति। एवं कदाचित् प्राप्तं प्राप्तव्यं भवति अज्ञानतः। यथा कंठे चामीकरं लब्धम् अज्ञानतः लिप्सते, तथैव कदाचित् लब्धमेव अन्यत् किञ्चित् अज्ञानतः लिप्सते इति। अपि च कदाचित् परिहृतम् एव परिहार्यं भवति। तत्र दृष्टान्तः यथा मोहावनद्धात्मा इत्युक्ते कश्चन भ्रान्तः, मोहावनद्धात्मा भयात् सः आत्मनः छायायां रक्षः पश्यति। भ्रांतिवशात् वस्तुतः सः आत्मनः छायां पश्यति। छायां दृष्ट्वा भ्रांतिवशात् इदं रक्षः इति चिन्तयति। कश्चन राक्षसो वर्तते, सः राक्षसः मम पृष्ठतः एव माम् अनुसरति इति चिन्तयति, माम् अनुगच्छति इति चिन्तयति। यदा यदा यत्र यत्र अहं गच्छामि तत्र तत्र मम पृष्ठतः एव अयमागच्छति इति भीतो भवति। छायां दृष्ट्वा भीतो भवति। तदा सः तस्माद् रक्षसः परिहारमिच्छति। तस्य रक्षसः परिहारमिच्छति। वस्तुतः तत्र राक्षसः नास्त्येव। राक्षसः परिहृत एव वर्तते तस्य अभावात्। तथापि अयं राक्षसः परिहार्यः इति चिन्तयति। तदेवोच्यते यथा मोहावनद्धात्मा भयात् आत्मनः छायायां स्वतः वर्जितं भवति। तत् परिहृतमेव भवति,
स्वरूपेण परिहृतम् एव तद्भवति। रक्षः राक्षसः राक्षसं रक्षः इति द्वितीयान्तं, रक्षस्य शब्दः रक्षः इति द्वितीयान्तं, राक्षसम् इत्यर्थः। राक्षसं भ्रान्त्या परिजिहीर्षति, भ्रान्त्या परिहर्तुम् इच्छति। तथा भ्रान्त्या वर्जितं परिजिहीर्षति, तथा कश्चन अन्योपि किञ्चित् अन्यदपि वस्तु भ्रान्त्या वर्जितमेव सत् परिजिहीर्षति, परिहर्तुमिच्छति इति परिहार्यम् एवं भवति कदाचित्। एवं प्राप्तव्यं परिहार्यञ्च एवं रूपं भवति कदाचित्। अपि च द्वितीयं प्राप्तव्यं परिहार्यञ्च कीदृशं भवति इत्युक्ते यच्च अपरिहृतं वस्तु, कदाचित् अपरिहृतं वस्तु परिहर्तुमिच्छति। व्यावहारिकदृष्ट्या अपरिहृतं किञ्चित् वस्तु वर्तते, मक्षिकादि, मक्षिका अस्ति, अस्मिन् प्रकोष्ठे मक्षिका वर्तते अथवा मशको वर्तते, तस्य परिहारः करणीयः, तदर्थं धूपादिकं प्रज्वाल्यम् इति विचिन्त्य अपरिहृतम् अपि कदाचित् परिहार्यं भवति। अपि च अलब्धं च लिप्सते, कदाचित् अलब्धं लिप्सते, वस्तुतः अलब्धं, मया धनं प्राप्तव्यं, धनं न प्राप्तम् इति अलब्धं कदाचित् लब्धुमिच्छति, प्राप्तुमिच्छति। एवं द्विविधः भवति, प्राप्तव्यं द्विविधं भवति, परिहार्यमपि द्विविधं भवति। प्राप्तं द्विविधं कथम्, अप्राप्तं प्राप्तं च इति। परिहार्यं द्विविधं कथम्, परिहृतम् अपरिहृतं च इति। व्याख्यानं पश्यताम्। स्वतः प्राप्तमेव कंठगतं सुवर्णभूषणं, चामीकरः इत्युक्ते सुवर्णभूषणं। स्वतः प्राप्तमेव कंठगतं, तस्याः स्त्रियः कंठे एव वर्तते, तस्मात् स्वतः प्राप्तं भवति। अज्ञानतः अप्राप्तं, किन्तु अज्ञानतः तदेव अप्राप्तम् इव भवति, तस्मात् प्राप्तुमिच्छति। तथा अविद्यमानत्वादेव स्वतः एव वर्जितं, स्वकीयच्छायायां भ्रान्त्यारोपितं राक्षसम्, आत्मनः छायायां भ्रान्त्या आरोपितं राक्षसम् अविद्यमानम् एव भवति। अविद्यमानत्वादेव स्वतः एव वर्जितं, मोहावृतान्तःकरणः इति मोहावनद्धात्मा इत्यस्य व्याख्यानं। मोहावनद्धात्मा इत्युक्ते मोहावृतान्तःकरणः, मोहेन नद्धः, नद्धः इत्युक्ते आवृतः, आत्मा अंतःकरणं यस्य सः मोहावनद्धात्मा इति बहुव्रीहि समासः। मोहेन नद्धः आत्मा यस्य सः मोहावनद्धात्मा। अत्र आत्मशब्दः अंतःकरणवाची, भयवशात् परिहर्तुमिच्छति। यच्च अन्यद्वस्तुतः अपरिहृतम्, अपि च अन्यत् किञ्चित् वस्तु वस्तुतः अपरिहृतं स्यात्, तत् कीदृशमित्युक्ते चोरव्याघ्रादि,
अलब्धं च वित्तादि परिहर्तुं प्राप्तुं च इच्छति इति द्वितीयमपि इत्यस्ति। अस्मिन् ग्रन्थे द्वितीयमपि इत्यस्ति, किन्तु द्वितयमपि इति पाठः साधीयान् इति भाति। द्वितीयमपि इत्यस्ति, द्वितयमपि इति पाठः साधीयान्। द्वितयमपि, द्वितयमपि इत्युक्ते द्वयम् अपि, प्राप्तव्यं परिहार्यं च द्विविधं दृश्यते इत्यर्थः। प्राप्तव्यं परिहार्यं च द्वयमपि द्विविधं दृश्यते। अग्रिमस्य श्लोकस्य सम्बन्धः तत्र एतेषु चतुर्षु विषयेषु प्राप्तये परिहाराय च विभज्य न्यायः प्रदर्श्यते। तत्र एवं सति एतेषु चतुर्षु विषयेषु, इदानीं चत्वारः विषयाः सन्ति इत्युक्ते प्राप्तव्यं द्विविधं, परिहार्यं द्विविधम्, एवं चत्वारः विषयाः भवन्ति। तेषु प्राप्तये परिहाराय च विभज्य पृथक् पृथक् न्यायः प्रदर्श्यते, उपायः प्रदर्श्यते। कस्य परिहारः कथं भवति, कस्य प्राप्तिः कथं भवति इति प्रदर्श्यते। व्याख्यानं भवतु एवं, तथापि तत्र तस्य कथं प्राप्तिः परिहारो वा इति आकांक्षायाम्। एवं भवतु इत्युक्ते प्राप्तव्यं परिहार्यं च द्विविधं भवतु, तथापि तत्र तस्य कथं प्राप्तिः, प्राप्तव्यस्य प्राप्तिः कथं भवति, परिहारो वा कथं भवति, परिहार्यस्य परिहारः कथं भवति इति आकांक्षा भवति, इति एवं ज्ञातुम् इच्छा भवति। तत्र तस्य समाधानत्वेन उत्तरश्लोकाभ्याम् अत्र उपायः प्रदर्श्यते। उत्तरश्लोकाभ्याम् इत्युक्ते श्लोकद्वयेन उपायः प्रदर्श्यते। प्राप्तौ परिहारे च यः उपायो भवति सः प्रदर्श्यते, विभज्य प्रदर्श्यते। अत्र न्यायः इत्यस्ति, न्यायः इत्यस्य उपायः इत्यभिप्रायः, न्यायः इत्यस्य अभिप्रायः उपायः इति। तत्र एतेषु इति, तत्र इत्युक्ते वस्तुतः अप्राप्ते स्वर्गादौ अपरिहृते च निरयादौ, तत्र अत्र सम्बन्धे तत्र इत्यस्ति खलु। वस्तुतः अप्राप्ते स्वर्गादौ अपरिहृते च निलयादौ आगमतः तदुपायान् विभागेन परिज्ञाय तदनन्तरम् अनुष्ठाय अनुष्ठानजनितादृष्टवशात् कालान्तरे तत्फलं लभते। एतत् सम्बन्धग्रन्थस्य तत्र इत्यस्य व्याख्यानं न भवति। एतत्तु श्लोकस्य व्याख्यानम्। इदानीं श्लोकं पश्यामः। प्राप्तव्यपरिहार्येषु ज्ञात्वोपायान् श्रुतेः पृथक् कृत्वाथ प्राप्नुयात् प्राप्यम्
तथानिष्टं जहात्यपि। इदानीं यत् वस्तुतः प्राप्तव्यम् अस्ति अपि च वस्तुतः परिहार्यमस्ति, तस्य प्राप्तये परिहाराय च कः उपायः इत्येतत् अस्मिन् श्लोके प्रदर्श्यते। अग्रिमे श्लोके यत् प्राप्तं वर्तते तस्य प्राप्तिः कथं भवति, यत् परिहृतं वर्तते तस्य परिहारः कथं भवति इत्येतत् अग्रिमे श्लोके प्रदर्श्यते। अस्मिन् श्लोके यत् वस्तुतः प्राप्तव्यम् अथवा वस्तुतः परिहार्यं वर्तते तस्य उपायः प्रदर्श्यते। प्राप्तव्यपरिहार्येषु इत्युक्ते यत् वस्तुतः प्राप्तव्यमस्ति, वस्तुतः प्राप्तव्यम् इति वस्तुतः किञ्चित् नास्ति। वस्तुतः प्राप्तव्यं वा परिहार्यं वा किञ्चित् नास्ति, किन्तु अज्ञानदशायां कश्चन चिन्तयति वस्तुतः इदं प्राप्तव्यम् इति, तदभिप्रेत्य इदमुच्यते। प्राप्तव्यपरिहार्येषु यत् अज्ञानदशायां वस्तुतः प्राप्तव्यम् इति भाति, अपि च यत् वस्तुतः परिहार्यम् इति भाति, तत्र श्रुतेः पृथक् उपायान् ज्ञात्वा, श्रुतेः उपायान् ज्ञात्वा तस्य प्राप्त्यर्थम् उपायः श्रुत्या प्रदर्शितो वर्तते। यदि स्वर्गादिकं प्राप्तव्यं तस्य प्राप्त्यर्थम् उपायः श्रुत्या प्रदर्शितो वर्तते। निरयादिकम् इत्युक्ते नरकादिकं परिहार्यं वर्तते। मया नरकः न प्राप्तव्यः इति नरकपरिहारेच्छा वर्तते। तस्मात् नरकपरिहारार्थम् अपि कश्चन उपायः अपेक्षितः। सः कीदृशः इत्युक्ते यानि कर्माणि श्रुत्या प्रतिषिद्धानि सन्ति तेषां वर्जनं करणीयं, तानि कर्माणि वर्जनीयानि भवन्ति। प्रतिषिद्धानां वर्जनं नरकपरिहारस्य उपायो भवति। एवम् आदौ श्रुतेः ज्ञात्वा अथ कृत्वा ज्ञानानन्तरं तत्र अनुष्ठानं भवति। प्राप्तव्यं परिहार्यं च ज्ञात्वा तस्य उपायान् ज्ञात्वा तदनुष्ठानं करणीयं भवति। अथ कृत्वा अथ प्राप्यं प्राप्नुयात्, यत् प्राप्यं स्वर्गादिकं वर्तते तत् प्राप्नुयात्। तथा अनिष्टं जहाति अपि, तथा अनिष्टम् अपि जहाति, अनिष्टस्यापि परिहारः संभवति। तत्र व्याख्यानं तत्र नाम एतेषु चतुर्षु विषयेषु वस्तुतः अप्राप्ते स्वर्गादौ यानि स्वर्गादीनि फलानि वस्तुतः अप्राप्तानि सन्ति, अपरिहृते च निरयादौ इत्युक्ते नरकादौ, नरकं तिर्यग्जन्म, नरकः तिर्यग्जन्म एतत् सर्वं परिहार्यं भवति। आगमतः तदुपायान् विभागेन परिज्ञाय, आगमतः इत्युक्ते शास्त्रात्, शास्त्रेण विभागेन पृथक् पृथक् तदुपायान् परिज्ञाय तदनन्तरम् अनुष्ठाय, ज्ञानानन्तरं तत्र अनुष्ठानमप्यपेक्षितं भवति। अनुष्ठानजनितादृष्टवशात्
अनुष्ठानात् अनुष्ठानेन किं जन्यते? अदृष्टं जन्यते। पुण्यपापरूपम् अदृष्टं जन्यते, अपूर्वम् इत्युच्यते। कालान्तरे तत्फलं लभते। तद् अदृष्टम्, अदृष्टद्वारा कालान्तरे तत्फलं प्राप्यते। एवम् अप्राप्तस्य प्राप्तौ अपरिहृतस्य परिहारे च एवम् उपायाः भवन्ति। कर्मकाण्डोक्ताः उपायाः भवन्ति। अथ अग्रिमस्य श्लोकस्य सम्बन्धः। अथ अवशिष्टयोः स्वभावतः एव। श्लोकं पठामः। वर्जित अवाप्तयोर्बोधात् हान प्राप्तिन कर्मणा मोहमात्रान्तरायत्वात् क्रियया तेन सिद्ध्यतः। अथ पूर्वोक्त वैलक्षण्येन अवशिष्टयोः, अवशिष्टयोः इत्युक्ते चतुर्षु यौ द्वौ अवशिष्टौ भवतः तयोः स्वभावतः एव इत्येतत् श्लोकेन सम्बध्यते। श्लोके वर्जितावाप्तयोः इत्यनेन सम्बध्यते। स्वभावतः एव वर्जितस्य, स्वभावतः एव अवाप्तस्य इत्युक्ते पूर्वमेव वर्जितो वर्तते सः विषयः, अथवा पूर्वमेव अवाप्तो वर्तते। तादृशयोः हानप्राप्ति इत्युक्ते परिहारः च प्राप्तिः च, हानं च प्राप्तिश्च। बोधात्, बोधात् भवति इत्युक्ते ज्ञानात् भवति। ज्ञानम् एव तादृशयोः हानप्राप्त्योः उपायः, न कर्मणा। कर्म तादृशस्य हानस्य वा प्राप्तेर्वा उपायो न भवति। कुतः? पूर्वमेव यत् प्राप्तं वर्तते तत् कर्मणा प्राप्तुं न शक्यते। तदज्ञानतः एव अप्राप्तवद् भवति, अप्राप्तम् इव भवति। तस्मात् ज्ञानात् अज्ञाननिवृत्तिरेव तस्य प्राप्तेः उपायो भवति, न कर्मणा। कुतः इत्युक्ते मोहमात्रान्तरायत्वात्। तत्र अन्तरायः, व्यवधानं किं वर्तते? मोहमात्रं तत्र व्यवधानं वर्तते, अज्ञानमात्रं तत्र व्यवधानं वर्तते। देशकालादीनां व्यवधानं नास्ति। तत्र देशकृतं वा कालकृतं वा अन्यत् किञ्चित् अन्येन केनचित् कृतं वा व्यवधानं नास्ति, किन्तु अज्ञानकृतम् एव व्यवधानं वर्तते। तस्मात् तत्र कर्म साधनं न भवितुमर्हति, ज्ञानमेव तत्साधनं। क्रियया तेन सिद्ध्यतः। तस्मात् ते इत्युक्ते हानप्राप्ति न सिद्ध्यतः, क्रियया न सिद्ध्यतः। वर्जितावाप्तयोः हानप्राप्ति क्रियया न सिद्ध्यतः। कर्म तत्र साधनं न भवितुमर्हति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।